श्रीहनुमतिस्तोत्रम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं तेन वृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावैदृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स्वयाति निर्यं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं तेन वृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावैदृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स्वयाति निर्यं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं तेन वृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावैदृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स्वयाति निर्यं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं तेन वृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावैदृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स्वयाति निर्यं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं तेन वृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावैदृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं। स्वयाति निर्यं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं तेन वृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स्वयाति निर्यं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं तेन वृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स्वयाति निर्यं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं तेन वृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स्वयाति निर्यं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं तेन वृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स्वयाति निर्यं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमं तेन वृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहं स्वयाति निर्यं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमम्। तेन वृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स्वयाति निर्यं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमम्। तेन वृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स्वयाति निर्यं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमम्। तेन वृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स्वयाति निर्यं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमम्। तेन वृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स्वयाति निर्यं ध्रुवम्। नमामि दूतं रामस्य सुखदं च सुरद्रुमम्। तेन वृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स्वयाति निर्यं ध्रुवम्। नमामि दूतं रामस्य। सुखदं च सुरद्रुमं। तेन वृत्तमहाबाहुं सर्वशत्रुनिबर्हणं नानारत्नसमायुक्त कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सत्तावै दृढमाहवे। वासिनं चक्रतीर्थस्य दक्षिणस्थ गिरो सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते। पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। सर्वथा मास्तु सन्देहो हरिः साक्षी जगत्पतिः। यः करोत्यत्र सन्देहं स्वयाति निर्यं ध्रुवम्। श्रीहनुमतिस्तोत्रं सम्पूर्णम्।